वैतिरंग तुष्टुवागुं सदुन भेड्यसे महिदेवा इदमेदाय सदनेनु शरदो यन्दु देवः यत्रान चक्राय रसं तनूनां पुत्राश्वयत्र हेतरो भवन्तु मान मध्यारिर्घतायुर्गन्त अदितिर्दारद्मन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवाः अदितिर्पञ्चजन अदितिर्जातमदितिर्जनिः त्वं शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिवनस्पतयः शान्तिः विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधे यतो यतः समीहसे ततो नो अभयं सन्नः कुरु प्रजाभ्यो अभयन्नः पशुभ्यो शान्तिर्शान्तिर्भवतु श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः सजीवपुरन्द्राभ्यां नमः वाणीकृपाभ्यां नमः एतत् कर्मदान देवताभ्यो नमः। प्रेम से बोलो गणेश भगवान के, गौरी माता के, लक्ष्मी नारायण भगवान के, सर्वो देवता की, सर्वो देवी की।